श्रीगुरुचरित्र अध्याय बावन्ना वा गुरुर्ब्रह्मा गुरुविष्णो गुरुर्देवो महेश्वरः गुरुरेवं परब्रह्म तस्मै श्रीगुरवे नमः नामधारक सद्गदितनामधारकसकम्पित अष्टभाव उदयोनि सात्विकसमाधिसुखेतो भानावरति त्वा येनि जगतादेतु हे ज्ञान तव आर्जवे चरित्रकथिले साङ्गता तु सर्वास करितो चरणास अवतरणी सांगा गुरु चरिताचा सारांश गुरुचरित्रमहिमाराञ्जना नाम धारका दिधली नामधारकादिधलि अमृतपानास विचारधनमाणि कमोति श्रीगुरुमूर्ति असङ्ख्यनामि अनेकरूपी कथाकथियलीया ग्रन्थी श्रीगुरुमणति मद्भजनी जे गायन गायनकरिति भक्ति त्या भक्ता घरिदृढनिष्ठे चिः प्रचिति धरुया च धरुयाचरण सिद्धमुनिन्नावन्दन नामधारका करुणि नमाना सुर करु या पारायण दिगम्बरादिगम्बरा श्रीपादवल्लभ दिगम्बरा दिगम्बरादिगम्बरा श्रीपादवल्लभ दिगम्बरा